ब्रह्मा विष्णु দৃশ্যটা এখনো आम दृश्यते দৃশ্যটা এখনো आम आम दृश्यते आम महोदय दृश्यते एतावत् पर्यन्तं भूतानां लक्षणं किम् इति ज्ञातं पञ्चभूतानि कानि तानि इत्युक्तौ पृथिव्यप्तेजो वायुवाकाशः इत्युक्तम् अथवा पृथिव्यप्तेजो वायुवाकाशाः इति वा वक्तुं शक्यते। अयं नवद्रव्याणां एकः विभागः अस्ति। अपरः विभागः अपि उच्यते यतः किम् इत्युक्तौ मूर्तद्रव्यम् इत्युच्यते। एतेषु नवसु द्रव्येष्वपि पुनः पञ्चमूर्तद्रव्याण्यपि सन्ति। तत्र पृथिवी जलं चः वायुः नाम पृथिव्यप्तेजो वायवः मनांसि अन्तिमं यद्द्रव्यं मनः एतानि मूर्तद्रव्याणि इति कथ्यन्ते। तर्हि मूर्तत्वं नाम किं? नाम मूर्तत्वम् इत्युच्यते खलु, तर्हि तत् किम् इति चेत् उच्यते क्रियावत्वं। क्रियावत्वं मूर्तत्वं। पूर्वम् एकवारम् उक्तं यत् केषुचित् द्रव्येषु क्रिया नापेक्षते न सम्भवति इत्युक्तं। तदानीं नापेक्षते इत्युक्तं किमर्थम् इत्युक्तौ सर्वत्र व्याप्तस्य पदार्थस्य पुनः अन्यत्र गमनस्य अपेक्षा नास्ति इत्यतः तत्र क्रियायाः आवश्यकता नास्ति इत्यतः तत्र क्रिया न भवति। कानि तानि इत्युक्तौ आकाशकालदिदात्माः आत्मानः सर्वव्यापिनः पदार्थाः। एते द्रव्याणि तानि सर्वव्यापीनि द्रव्याणि। तर्हि एतेषु क्रिया नैव, अन्येषु तावत् क्रिया भवति। एवं किमर्थम् इत्युक्तौ इदानीं पार्थिवं नाम बहु पार्थिवम् अस्माकम् अस्ति, पार्थिवम् अस्माकं शरीरं पार्थिवमस्ति, कन्दुकं भवतु, यत्किञ्चित् वस्तु यत् प्रायः अस्माभिर्दृश्यते तत् प्रायः पार्थिवं, सालिड् रूपेण यत् प्रायः दृश्यते अस्माभिः तत्सर्वं पार्थिवमेव। तर्हि तस्य चलनं तावत् ज्ञायते, चलनं नाम क्रिया तत्र ज्ञायते, या काचिदपि वा भवतु क्रिया ज्ञायते। एवमेव जले जलं यद्यपि द्रवरूपं तत्र तथापि तत्र क्रिया अस्ति, यतः जलं प्रवहति, नदी प्रवहति इति तत्रापि काचित् क्रिया अस्ति। एवमेव तेजः अस्ति, तेजः कथं भवति? तेजः ऊर्ध्वं ज्वलति, ऊर्ध्वं ज्वलति, तर्हि तत्रापि काचित् क्रिया अस्ति इत्येव तस्य आशयः खलु। तर्हि एवं रीत्या एतेषु पृथिव्यप्तेजस्सु तु चक्षुरिन्द्रियेणैव क्रिया अस्ति इति अस्माभिर्ज्ञायते। वायुः यः अस्ति सः सर्वदा गतिमान्, नाम सर्वदा चलति सः। वायुः इतस्ततः वाति इत्युच्यते संस्कृते, वायुर्वाति इत्युच्यते, तत् अस्माभिर्ज्ञायते। किन्तु तत् अगिन्द्रियेण ज्ञायते, चक्षुरिन्द्रियेण नैव ज्ञायते। किन्तु चक्षुरिन्द्रियेणापि वायुर्वाति इति वक्तुं शक्यते। तत् कथम् इति चेत् यदा वायुर्वाति तदानीं बहिः पश्यामश्चेत् वृक्षाः कम्पन्ते, तेषां कम्पनं भवति, वृक्षाणां कम्पनं भवति। तर्हि वृक्षाणां कम्पनं किमर्थं भवति इत्युक्तौ वायुवशात् भवति। तर्हि वायौ क्रिया अस्ति इत्यतः एव वृक्षे क्रिया। तर्हि तेनापि अस्माभिः अनुमातुं शक्यते, यद्यपि वायुः वायौ रूपं नास्ति इत्यतः वायुः चक्षुरिन्द्रियेण वाति इति वक्तुम् अस्माभिर्नैव शक्यते, तथापि वृक्षे रूपमस्ति, वृक्षेषु रूपमस्ति, अतः वृक्षाणां कम्पनं दृश्यते, तेन कम्पनेन वायोः तत्र क्रिया अनुमीयते, इदमेव अनुमानम् इत्युच्यते। अग्रे ज्ञायते अनुमानं नाम कथं भवति इत्यादिकम्। अनुमानम् अनुमितिः इत्युच्यते, अनुमितिर्नाम इन्फरेन्स् इति आङ्ग्लभाषायां संज्ञा भवति। एवं रूपेण वायोः अपि इदं ज्ञायते। किन्तु मनः यदस्ति तत् परमाणुरूपम्, अतः तत्र क्रिया अस्ति वा न वा इत्यत्र इन्द्रियं तत्र प्रमाणं न भवति, किन्तु युक्त्या एव उच्यते। तत्र सर्वत्र शरीरे मनः प्रसरति, नाम इतस्ततः तत्र चलति तन्मनः। तत्र एकम् उदाहरणं वक्तुं शक्यते। इदानीं कुत्रचित् अङ्गुल्यां व्रणः जातः इति मन्यताम्, अङ्गुल्याम् अथवा इदं
सूची भवति खलु नीडल् तेन सह तत्र किमपि संयोगवशात् तत्र क्लेशः जातः तेन ज्ञायते अस्माकं तत्र व्रणं जातम् इति ज्ञायते तेन तत्र अङ्गुल्यामेव वेदना भवति यदि सूची तत्र अङ्गुल्यया सह सम्बद्धः सूच्या अङ्गुली दष्टः तदानीम् अङ्गुल्यामेव तत्र किं बाधा ज्ञायते न तु शिरसि शिरसि यदा वेदना भवति तदा पादे वेदना नास्ति किमर्थमित्युक्तौ मनः तत्र अस्तीत्यते एव तत्र अस्माभिः सा वेदना अनुभूयते इत्यतः मनः इतस्ततः चलति इति अङ्गीकर्तव्यमेव अतः मनः अपि अपरमाणुरूपं चलति ज्ञातुं शक्यते इत्येवं रूपेण एतेषु पञ्चस्वपि क्रिया अस्ति नाम पृथिव्या तेजो वायु मनस्सु पञ्चस्वपि क्रिया अस्ति इति ज्ञायते अतः क्रियावत्त्वम् एतेषां मूर्तत्वं नाम सर्वमूर्त इदानीं विभुत्वं नाम विभुपदार्थाः इति उक्तम् एतदतिरिक्तः कष्टविभागः अन्यः अस्ति विभुपदार्थः तर्हि भूतपदार्थाः इति नाम भूतपदा भूतद्रव्याणि इति एकः विभागः मूर्तद्रव्याणि इत्यपरः विभागः तृतीयः विभागः कः इत्युक्तौ विभुद्रव्याणि इति कानि तानि विभुद्रव्याणि इत्युक्तौ सर्वत्र व्यापीनि आकाशकालदिगात्माः एते विभुद्रव्याणि इति कथ्यन्ते एवं रीत्या त्रेधा पुनः द्रव्याणां कथं क्लासिफिकेशन् इत्युच्यते विभागं भवति एक समुदायः समूहः अस्माभिः कल्पयितुं शक्यते तत्र विभुत्वं नाम किं मूर्तत्वं नाम क्रियावर्तम् इति ज्ञातं विभुत्वं नाम किं सर्वमूर्तद्रव्यसंयोगित्वम् इत्युच्यते सर्वमूर्तद्रव्यसंयोगित्वं सर्वाणि यानि मूर्तद्रव्याणि मूर्तद्रव्याणि नाम कानि क्रियावन्ति द्रव्याणि तर्हि कानि कानि इदानीम् उक्तानि पृथिव्यप् तेजो वायुमनांसि एतादृशानां सर्वेषां मूर्तद्रव्याणां संयोगः विभुदार्थौ सर्वदा भवति सर्वमूर्तद्रव्यसंयोगित्वं संयोगः अस्य अस्ति इति संयोगी तर्हि संयोगसम्बन्धवैशिष्ट्यं संयोगसम्बन्धवत्वम् इति इदं तत्र येषु विद्यते तेषां भूत किं विभुत्वम् उच्यते विभुपदा विभुद्रव्याणि इति उच्यन्ते तानि तानि पुनः उच्यते आकाशकालदिगात्मानः एते तदेव इदानीं पठामः पृथिवी जलं तेजः वायुः मनः इत्येतानि पञ्चमूर्तद्रव्याणि मूर्तत्वं नाम क्रियावत्त्वं क्रियावत्त्वं मूर्तत्वम् एषु पञ्चसु द्रव्येषु क्रिया विद्यते तानि चलन्ति कन्दुकं पृथिवी तच्चलति उदाहरणमुच्यते एवमेव अस्माकं शरीरं पार्थिवं तपि चलति एवं जलमपि प्रवहति जलमपि प्रवहति अतः प्रवाहः तत्र प्रवहति नाम तत्र क्रिया अस्ति इति ज्ञायते अग्निः ऊर्ध्वं ज्वलति तर्हि तत्र क्रिया अस्ति वायुः सदा गतिमान् वायुः सदा गतिः नाम तत्रापि क्रिया विद्यते तत् कथं ज्ञायते इत्युक्तं त्वगिन्द्रियेण वा ज्ञायते वायुः वायुर्वा इदानीं व्यञ्जनं तत्र फ्यान् संस्थाप्यते तर्हि अस्माकं वायुः सम्यक् आगच्छति चेदेव इदानीं तत्र स्वेदस्य अपसरणं भवति तर्हि तेन किम् अस्माभिः ज्ञायते एव त्वगिन्द्रियेण वायुः वाति इति तदापि वक्तुं शक्यते अथवा वृक्षाणां कम्पनेन अनुमातुमपि शक्यते वायुः सदा गतिमान् मनस्तु शरीरान्तः सर्वत्र चलति अतः एषु पञ्चसु द्रव्येषु क्रिया अस्ति इति कारणतः तानि मूर्तद्रव्याणि इत्युच्यन्ते अनन्तरम् आकाशकालदिगात्मानस्तु विभुद्रव्याणि मया उक्तं खलु विभुद्रव्याणि भवन्ति एतानि विभुत्वं नाम किम् इति अत्र नोक्तं तथापि विभुद्रव्यविभुत्वं नाम सर्वमूर्तद्रव्यसंयोगित्वम् अतः सर्वमूर्तद्रव्यसंयोगवत्त्वम् इति वक्तुं शक्यते तानि सर्वत्र व्याप्तानि कानि तानि आकारदिग आत्मात्मक आत्मरूपविभुद्रव्याणि सर्वत्र व्याप्तानि अतः तेषु क्रिया नास्ति तानि अमूर्तानि इत्यप्युच्यन्ते विभुद्रव्याणि अमूर्तानि भवन्ति किमर्थं मूर्तं क्रियावद्भवति चेत् अमूर्तं क्रियारहितं भवति अतः एतेषु क्रिया नास्ति इत्यतः तानि अमूर्तानि इति कथ्यन्ते इत्थं नवद्रव्याणि निरूपितानि निरूपितानि नवद्रव्याणि तर्हि नवद्रव्याणां कथं विभागः अस्ति पृथिव्य तेज वायु आकाशकालदिगात्म दिक् आत्मा नवद्रव्याणि एतेषां विभागः पश्यन्तु कथमस्ति भूतद्रव्याणि कानि भूतद्रव्याणि पृथिव्य तेज पृथिवी आप
आपः तेजः वायुः आकाशः एतानि भूतद्रव्याणि मूर्तद्रव्याणि कानि पृथिवी आपः तेजः वायुः मनः एतानि मूर्तद्रव्याणि विभुद्रव्याणि कानि आकाशः कालः दिक् आत्मा एतानि विभुद्रव्याणि अनित्यद्रव्याणि पृथिवी आपः तेजः वायुः अत्र अनित्यद्रव्याणि इति अस्माभिकं पूर्वमपि मया उक्तं साद्विविधा ताहद्विविधाः नित्याः नित्याश्च इति नित्याः अनित्या नित्या नित्या चेति नित्यमनित्यं च इति यत्र मूले आगतं कुत्र आगतं मूले केषु पदार्थ द्रव्येषु आगतम् एतेषु चतुर्ष्वेव एवं रूपेण विभागः अस्ति अतः अनित्यद्रव्याणि कानि पृथिवी आपः पृथिव्याप्तेजो वायवः अथवा पृथिवी आपः तेजः वायुः नित्यद्रव्याणि कानि इत्युक्तौ परमाणवः नाम पृथिव्यादिचतुष्टय परमाणवः परमाणवः नाम पृथिव्याप्तेजो वायूनां परमाणवः आकाशकालदिगात्ममनः मनांसि एतानि परमाणवः नाम पृथिव्यादिचतुष्टय परमाणवः इति अत्र अस्माभिर्योजनीयम् आकाशः कालः दिक् आत्मा मनः इति एतानि नित्यद्रव्याणि भवन्ति इत्येवं रूपेण नवद्रव्याणामपि विभागः अयं विभागः स्मर्तव्यः सम्यक् अत्र सम्यक् निरूपितं विद्यते एतेषां नाम भूद्रव्याणि कानि मूर्तद्रव्याणि कानि विभुद्रव्याणि कानि अनित्यद्रव्याणि कानि नित्यद्रव्याणि कानि इति अस्माभिः सम्यक् अत्र स्मर्तव्यम् अस्य उपयोगः अग्रे अवश्यं सम्यक् भवति एतेषाम् एवं रीत्यापि स्मरणम् अत्यावश्यकम् एतावत्पर्यन्तम् अवगतं वा किमपि सन्देहः अस्ति चेत् पृच्छन्तु अवगतः वा आं महोदय आं महोदय